हरि ओम्। श्रूयते? श्रूयते महोदय। नमः सर्वेभ्यः। किञ्चित् विलम्बः जातः, क्षम्यताम्। अद्य वयं विवक्षुगणं कथं चालयामः, किमर्थम् एषः वर्गः अस्ति, कथं चालनीयम् इति पश्यामः। प्रथमः प्रश्नः, अस्मासु बहवः गतसमये चालितवन्तः इति मन्ये। कति जनाः चालितवन्तः, स्मरन्ति वा? आम्, अहं चालितवान्। अस्तु, अन्य कोऽपि? अहमपि चालितवान्। अस्तु, इतोपि केचन चालितवन्तः। तर्हि तत्र अस्माकं उद्देशः गतसमये अपि अस्मिन् समये अपि उद्देशः अस्ति। इदानीं मे मासे प्रशिक्षणं वर्तते। तत्र ये प्रशिक्षणार्थिनः आगमिष्यन्ति तेषां भाषाभ्यास श्रूयते खलु? तेषां भाषाभ्यासार्थं वयं एकं वर्गं स्थापितवन्तः। अस्मिन् वर्गे वयं भाषाभ्यासं कारयामः, तेषां शुद्धताम् आनेतुं प्रयत्नं कुर्मः। अनन्तरं क्षिप्रता इत्युक्ते फ्लुयेन्सि इति वदामः खलु, तदपि आनेतुं प्रयत्नं कुर्मः। अत्र सर्वेषां सहभागः आवश्यकः वर्तते। अत्र वर्गं चालयामः खलु तदा। अहम् इदानीम् एकं दर्शिकाम् उद्घाटयामि, एकनिमिषम्। शेर् एक्सेस् अस्ति खलु? कोर्स् अस्ति वा? अत्र तु अस्ति। दृश्यते खलु स्क्रीन्? आम्, दृश्यते। तर्हि अत्र वयं व्याकरणदोषाणां निवारणं कर्तुं प्रयत्नं कुर्मः। अनन्तरं यत्र अनुचित पदप्रयोगः अस्ति तस्य स्थाने कः शब्दः उचितः, कः शब्दः योग्यः इति वयं तस्य अपि निवारणं कुर्मः। उच्चारणदोषाः सन्ति चेत् तस्यापि निवारणं कुर्मः। तर्हि अत्र वाक्पटुता, क्षिप्रता, धाराप्रवाहः, तत्त्रयस्य विषये वयं प्रयत्नं कुर्मः। अनन्तरं नूतनपदज्ञानमपि अत्र भवति, व्याकरणज्ञानवृद्धिः अपि भवति। तर्हि कथं हरि ओम् गोविन्द महोदय, एकनिमिषं पूर्व किं सञ्चिकाम् उद्घाटयतु कृपया। अत्र क्षिप्रता इत्युक्ते किम् अपेक्षितम्? क्षिप्रता इत्युक्ते बहुवारं जनाः इति मध्ये मध्ये वदन्ति खलु, झटति न वदन्ति। मातृभाषया चिन्तयित्वा अनुवादं कुर्वन्ति, तर्हि इति बहुवारं वदन्ति, तादृशं। तर्हि अत्र भाषणं सम्भाषणम् इत्युक्ते सम्भाषणं द्वयोः मध्ये सामान्यतः भवति। भाषणम् एकः एव वदति, अन्ये सर्वे शृण्वन्ति, तादृशं। तत्र निरीक्षणम् इत्युक्ते वयं प्रथमम् एकस्य कृते अवसरं दद्मः, सः भाषणं करोति। भाषणम् इत्युक्ते अत्र एकं
एकं पदं दद्मः, उदाहरणार्थं गृहं। यत्र तेषां चिन्तनं न भवेत्, केवलं वक्तव्यं। तस्य वस्तोः विषये सर्वे जानन्ति, ते सर्वं जानन्ति, केवलम् अत्र भाषाभ्यासः अस्ति, न तु गृहे किं किं अस्ति, किं किं नास्ति। गृहस्य ज्ञानम् अस्ति एव, अत्र सम्भाषणस्य भाषणस्य अभ्यासः। तर्हि प्रथमम् अवसरं समयं दद्मः, वयं सर्वे तत्र दोषान् लिखामः, अनन्तरं तस्य निरीक्षणं कुर्मः। एतादृशं। तर्हि अत्र केचन नियमाः अस्माभिः पाल्यन्ते चेत् सम्यक् भवति। उदाहरणार्थम् एतत् कथं चालनीयमिति। एका एकस्य अन्यैः दत्तस्य विषये, उदाहरणं गृहम्, अत्र गृहम् इति अभवत्, गृहम् इति स्वीकुर्वन्तु। गृहम् इति विषये सा वदति, तदा एषः स्टाप् वाच् चालयति। किमर्थं? समयनिर्धारित भवतु एतदिति। नो चेत् एवमेव अर्धहोरा एकहोरा तादृशं नास्ति, समयनिर्धारितं निमिषद्वयं, सामान्यतः वयं निमिषद्वयमेव दद्मः, सः स्टाप् वाच् चालयति। यदा सा वदति, सर्वे तस्याः भाषणे जातान् दोषान् लिखन्ति सर्वे। सर्वैः लेखनीयं। तस्मिन् क्षणे न वक्तव्यं किमपि, निवारणं किमपि न वक्तव्यं, केवलं श्रोतव्यं। निमिषद्वयं यत् अवसरः अस्ति तस्यै दातव्यं। अन्ये सर्वे शृण्वन्ति, दोषान् लिखन्ति। अनन्तरं किं भवति, समयः समाप्तः इति एषः वदति, अतः स्टाप् वाच् पश्यन् अस्ति खलु, तदा एषा भाषणं स्थगयति। अनन्तरं सर्वे किं कुर्वन्ति, भाषणे उत्तमांशान् प्रथमं वदन्ति। तस्याः भाषणे किम् उत्तमम् आसीत्, आत्मविश्वासवर्धनार्थम्। अनन्तरं वयं दोषान् वदामः, कुत्र कुत्र दोषाः जाताः इति। तत्र तस्य चर्चा अपि भविष्यति। सर्वैः वक्तव्यमेव भवति अत्र, केवलं शिक्षकेन एव वा एकेन जनेन एव वक्तव्यमिति नास्ति। सर्वैः, यथा ग्रूप् डिस्कशन् इति वदामः, सामूहिकचर्चा, तादृशम् अस्माभिः वर्गः चालनीयः। एवं भवति। अनन्तरम् अन्य कोऽपि तस्य अन्यस्य कृते वयम् अवसरं दद्मः, एवं प्रचलति। तर्हि अस्तु, तर्हि अस्माभिः अत्र किं करणीयं, कथं निरीक्षणं करणीयम् इति पृष्टे सति तदेव, प्रत्येकं जनस्य भाषणात् अनन्तरं तस्य भाषणस्य निरीक्षणम्, अनन्तरम् अन्यस्य भाषणम्, एवम्। अस्तु, भाषणस्य मध्ये एव स्थगयित्वा न वक्तव्यं किमपि। निर्बद्धसमयात् अनन्तरमेव सम्भाषणस्य निरीक्षणं भवेत्, मध्ये मध्ये न भवेत् इति। उत्तमांशाः अपि प्रथमं वक्तव्याः, उत्तमांशाः। एतत् सर्वं वयं दृष्टवन्तः। दोषाणाम् उल्लेखः भवेत्, किन्तु उल्लेखः भवेत्, निवारणमपि भवेत्, यदा निरीक्षणं वयं कुर्मः खलु तदा। तर्हि नूतनशब्दानां प्रयोगः अस्ति चेत् तदपि वदामः। यत् पदं वयं पूर्वं न जानीमः, सः अमुक जनः उपयोगं करोति, भाषणकारः, तस्य विषये वयं वदामः। उच्चारणदोषाः सन्ति चेत् तदपि वयं वदामः। अन्यभाषायाः पदं प्रयुक्तं चेत् संस्कृतपदं वक्तव्यं। न ज्ञायते चेत् अनन्तरं कोशं दृष्ट्वा वयं गणे सूचयामः, तादृशं लिखामः। सर्वाणि पदानि वयं जानीमः इति नास्ति। बहूनि आधुनिकपदानि सन्ति, तेषां संस्कृतपदानि वयं न जानीमः, तर्हि लिखित्वा अनन्तरं वयं स्थापयितुं शक्ष्यामः। व्याकरणदोषाणामपि चर्चा भवेत्। न स्पष्टं चेत् अनन्तरम् अन्यं कमपि पृष्ट्वा वा वयं दृष्ट्वा वा वयम् अनन्तरं सूचयामः। तर्हि एतादृशं वयं निरीक्षणं कुर्मः। नियमाः नाम सर्वे वयं जानीमः एव,
तदर्थं केवलं सर्वेषां ज्ञानार्थं परिमितसमये एव भाषणं वा सम्भाषणं भवेत्। सम्भाषणं नाम तत्र द्वयोः सम्भाषणं भवति। तस्य विषये अपि अग्रे वदामि कथम् इति। उदाहरणार्थं बस् स्थानके पुरुषद्वयम् अस्ति, एतस्मिन् सन्दर्भे वदन्तु कथं द्वयोः पुरुषयोः बस् स्थानके सम्भाषणं भवति तादृशं। तर्हि परिमितसमयः दातव्यः, तेन एव सम्यक् भवति एतत्, नो चेत् सम्यक् न भवति। तर्हि एतस्य विषये सर्वेषाम् अवधानं भवेत्। अस्माकं मोबैल् मध्ये स्टाप् वाच् इति अस्ति, तद्वयं चालयामः, निमिषद्वयं दत्वा वयं स्थगयामः। भाषणमस्ति चेत् निमिषद्वयं पर्याप्तं। सम्भाषणम् इत्युक्ते चर्चा, सम्भाषणं द्वयोः तादृशमस्ति चेत् किञ्चित् अधिकसमयः दातव्यः। कदाचित् सामूहिकसम्भाषणमपि भवति, चर्चा भवति, तदा इतोपि किञ्चित् 5 निमिष 6 निमिष 7 निमिषाः भवेत्, किन्तु परिमितसमये एव भवति। तद् बहु मुख्यमस्ति। तदेव समयपालनं प्राधान्यमस्ति। वयं तस्य कृते पूर्वसिद्धता नास्ति अत्र। तर्हि यः यः कोऽपि वदति तस्य कृते अन्यैः पदं दातव्यं। सः पूर्वमेव सिद्धतां कृत्वा आगच्छति, तेन कोऽपि लाभः नास्ति। उदाहरणार्थम् एकः चिन्तयतु, गृहे पूर्वमेव वर्गात् पूर्वमेव नदी इति पदं स्वीकृत्य एक पृष्ठपर्यन्तं पूर्वमेव लिखित्वा तत्र आगत्य पठति चेत् लाभः नास्ति। तत्र चिन्तनमपि संस्कृतेन भवतु इति एव अस्ति। तदर्थं वयं सुलभपदानि दद्मः। यत्किमपि अस्ति अत्र बहु सुलभमेव अस्ति उपक्रमाः, ते वदेयुः, संस्कृतेन चिन्तनमपि भवेत् इति अस्माकम् उद्देशः अस्ति। तर्हि तस्य कृते अन्यैः विषयः दातव्यः, तेन पूर्वसिद्धता न करणीया इति। सर्वैः दोषाणां लेखनं करणीयमेव इति वक्तव्यम्। सर्वे पुस्तिका तथा लेखनी सर्वैः आनेतव्या। तत्र दोषान् यत्किमपि ते जानन्ति दोषान् लिखामः, सर्वैः लेखनीयं, न केवलं शिक्षकेन। शिक्षकः अपि अत्र एकः वर्गार्थी एव भवति अत्र सामान्यतः। शिक्षकः इत्युक्ते तत्र बहु भिन्नपात्रं नास्ति एव, सः अपि तत्र नियन्त्रकः इति वक्तुं शक्यते। शिक्षकः नास्ति सः, सामान्यतः नियन्त्रकः इति। यदा दोषान् लिखामः, यथा सामूहिकचर्चा अस्ति इति चिन्तयतु। अनन्तकथारचना इति एकः उपक्रमः अस्ति, तत्र सर्वे एकैकं वाक्यं वदेयुः, कथायाः रचनां कुर्युः इति। यद् सम्भाषणशिबिरे अपि एषः पाठनबिन्दुः अस्ति खलु, तादृशमेव अत्रापि 5-6 निमिषपर्यन्तं सर्वे एकैकं वाक्यं वदन्ति। तत्रापि एकः एकं वाक्यं वदति, अन्य तत्र दोषः अस्ति चेत् सर्वैः लेखनीयम्। अन्य कोऽपि अन्य वाक्यं वदति, तत् एवमेव चक्रं प्रवर्तते। तत्र कः किं दोषम् उक्तवान् तद् न आवश्यकं, दोषस्य चर्चा आवश्यकी, तस्य निवारणम् आवश्यकं। तर्हि कः इति उक्तवान् तस्य विषये अस्माकम् अवधानं तावत् मास्तु। आवश्यकं चेत् वदामः, किन्तु दोषकर्तुः पायिण्ट् औट् इति वदामः खलु, तादृशं न करणीयम्। एतत् पूर्वमपि उक्तं, मध्ये मध्ये स्थगनं न करणीयम्। दोषदर्शने उपहासः न भवेत्, व्यङ्ग्योक्तिः न मास्तु, एतत् वयं सर्वे जानीमः। ऋता विनोदः मास्तु, उक्तस्य दोषयुक्तपदस्य वारं वारम् उल्लेखः, तेन भाषणकारस्य परिहासः मास्तु इति। सः किमपि उच्चारणदोषः भवेत् वा अन्यत् किमपि वा भवेत्, सः वदति, तस्य वारं वारं वयम् उल्लेखं न कुर्मः। नकारात्मकप्रतिक्रिया मास्तु,
नेगेटिव् फीड्बैक् इति वदामः। भवान् सम्यक् न वदति एव, बहुवर्षेभ्यः अस्ति तथापि न, एतत् सर्वं मास्तु। तत्र दोषाणां चर्चा एतादृशं न वक्तव्यम्, एतादृशं वक्तव्यं, तावदेव। हा, यः भाषणकारः अस्ति, यः तत्र वर्गार्थी अस्ति, तेनापि सकारात्मकं स्वीकरणीयम् इति अपि एकः मुख्यः अंशः अस्ति। तर्हि वर्गनियन्त्रकेन एतदपि द्रष्टव्यं। यः बहु सूक्ष्मः अस्ति, अन्य कोऽपि दोषान् न वदति एव, तत्र न भवति एव खलु। एषः वर्गः एव दोषनिवारणवर्गः अस्ति। तर्हि तादृशं कोऽपि चिन्तयति, भावयति चेत् नियन्त्रकः तेन सह अनन्तरं वार्तां कुर्यात्। हा, चर्चा भवेत् किन्तु विवादः मास्तु, कुवादः मास्तु। तत्र दोषाः सन्ति, तत्र दोषाणां चर्चां कुर्मः, किन्तु बहु समयं स्वीकरोति चेत् अनन्तरं तस्य निवारणं भवेत्। तदेव विवक्षुगणचालकः अपि एकः सहभागी एव। सः चालकः अपि तत्र सहभागं स्वीकुर्यात्। सः अपि एकस्य विषये सः अपि वदेत्, तस्य दोषान् अपि सर्वे लिखेयुः। सः केवलम् उपविश्य भवन्तः कुर्वन्तु अहं पश्यामि, एतादृशं मास्तु। चालकः अपि तत्र सहभागं स्वीकुर्यात्, तेन सर्वेषाम् उत्साहवर्धनं भवति। अनन्तरं चालकः सम्यक् वदति चेत् तेषां प्रोत्साहः भवति, मया अपि एतादृशं वक्तव्यम् इति। तदर्थं विवक्षुगणचालकः अपि सहभागी एव अत्र। लघुगणः भवेत्, तत्र 5 वा 6 जनाः 7 जनाः एव पर्याप्तः। तेन सर्वेषां कृते अवसरः लभ्यते। बहु बृहत् गणः अस्ति चेत् सर्वेषां कृते अवसरः न लभ्यते। हा, तर्हि इदानीम् अस्माभिः किं करणीयम् इति। 10 दिनानि सन्ति अस्माकं हस्ते। तर्हि तत्र किं किं पाठनीयम् इति अहम् एकां पाठन समयसारिणी सदृशम् अहं कृतवान्। तर्हि तस्मात् पूर्वं एतावत्पर्यन्तं प्रश्नाः सन्ति चेत् पृच्छन्तु। सर्वं स्पष्टमस्ति वा? ये प्रथमवारम् एतत् कुर्वन्तः सन्ति, स्पष्टमस्ति वा एतत्? आम् आम्, स्पष्टमस्ति। अस्तु। हा, अत्र तर्हि कथम् इतोपि केचन सूचनाः सन्ति, काश्चन सूचनाः। हरि ओम् महोदय, किञ्चित् ज़ूम् करोति वा? स्पष्टं। करोमि। अस्तु अस्तु, एकम्। इदानीं दृश्यते? आं, सम्यक् दृश्यते। हा, 10 निमेषाणां पूर्वमेव वयं वर्गं प्रविशामः। हा, एतत् कथं चाल्यते इति प्रथमं वदामि। ज़ूम् मध्ये एव भवति, तत्र ब्रेकौट् रूम् क्रियन्ते। यथा यथा शिक्षकाः आगच्छन्ति ब्रेकौट् रूम् मध्ये प्रेषयामः वयम्। एकैकस्मिन् ब्रेकौट् रूम् मध्ये एकः शिक्षकः भवति, कुत्रचित् शिक्षकद्वयमपि भवेत्। तत्र वयं छात्रान् प्रेषयामः यथा यथा ते आगच्छन्ति। तर्हि अमुक शिक्षकस्य कृते अमुक छात्राः एव 10 दिनपर्यन्तम् इति नास्ति अत्र। अस्तु, एतत् स्पष्टं भवेत् सर्वेषां कृते। अद्य मम कृते एते 6 छात्राः सन्ति, श्वः ते एव मम कृते भवन्ति इति नास्ति अत्र। एतत् किमर्थं वयं कृतवन्तः? एतेन नियन्त्रणं सुलभं भवति। एकस्य शिक्षकस्य कृते एते एव 7, 8, 5, 6 छात्रान् इति नियोजयामः। तेन किं भवति, मध्ये मध्ये शिक्षकाः एकं दिनं न आगच्छेत्,
तर्हि तान् छात्रान् किं कुर्मः वयं? तस्य कृते अन्य शिक्षकः नियोजितः करणीयः भवति। छात्रेषु अपि केचन कदाचित् न आगच्छन्ति, तर्हि तत्र अन्ये छात्रान् वयम् अस्माभिः योजनीयं भवति। एवम् अनन्तरं तेषां गणः, सम्पर्कः इत्यादि इत्यादि बहवः समस्याः सन्ति। तदर्थं यत् पाठनवस्तु अस्ति तत् समानमस्ति सर्वेषां कृते। प्रतिदिनमपि अस्माभिः किं किं करणीयं तदपि निश्चितमस्ति पूर्वमेव। तर्हि छात्राः शिक्षकाः भिन्नभिन्नाः भवेयुः, चिन्ता नास्ति। तेन सर्वेषां सर्वान् भिन्नभिन्नजनान् अपि वयं द्रष्टुं शक्ष्यामः। अत्र शिक्षकस्य पात्रं यथा मया उक्तं वर्गनियन्त्रणमेव अस्ति। तर्हि एतादृशं वयं कृतवन्तः। तर्हि शिक्षकाः चालकाः इति वदामि अहं, विवक्षुगणचालकाः अस्माभिः सर्वैः किञ्चित् 5 निमिष वा 10 निमिष पूर्वमेव वयं वर्गं प्रविशामः। तेन तन्त्रांशगणस्य कृते साहाय्यः भवति। अस्तु। नो चेत् किं भवति, अत्र बहवः पञ्जीयनं कृतवन्तः, तर्हि जूम् इत्यस्य 100 जनानां कृते एव अस्ति खलु, तदपि प्रथमदिने द्वितीयदिने प्रायः अधिकाः जनाः आगच्छेयुः इति दृश्यते। तर्हि वयं किञ्चित् पूर्वमेव प्रविशामः। हा, तर्हि प्रथमे दिने वयं सर्वे वर्गस्य स्वरूपं यथा अस्माभिः दृष्टं खलु तथा कथयामः किञ्चित् 5 निमिषपर्यन्तं। कालावधेः निर्बन्धः मुख्यः अस्ति। भवतां चलदूरवाण्यां स्टाप् वाच् मध्ये एतत् कुर्वन्तु। सर्वे एतत् जानन्ति इति मन्ये। क्लाक् मध्ये गच्छामः, तत्र स्टाप् वाच् इति भवति, तत्र स्टार्ट् स्टाप् तावदेव। आदौ चालकः एव समयस्य पालनं कुर्यात्। वर्गद्वयात् अनन्तरम् अन्य कस्य कृते अपि वयं वक्तुं शक्ष्यामः, भवान् समयं पश्यतु इति। हा, निरीक्षणे अपि प्रथमम् उत्तम अंशान् वदामः। हा, लेखनम् आवश्यकमस्ति। एतद् वारं वारम् अस्माभिः वक्तव्यं। ते न कुर्वन्ति लेखनं, तेन किं भवति, वयं न स्मरामः। तर्हि भवन्तः अपि लिखन्तु, ते अपि सर्वे लिखेयुः, तेन चर्चा सम्यक् भवति। हा, प्रतिदिनं वयं किञ्चित् आदौ एव सर्वेषाम् हस्ते पुस्तिका लेखनी अस्ति वा इति पृच्छामः वयं, नो चेत् ते स्वीकृत्य आगच्छेयुः। अत्र तन्त्रांश अभिजित् जी, भवान् गणे अपि एतत् प्रेषयतु, पुस्तिका लेखनी आवश्यकी छात्राणां गणे। स्मारणं कुर्मः वयं प्रतिदिनं। चालकाः विवक्षगणचालकाः अपि कुर्युः, ये तन्त्रांशगणजनाः सन्ति ते अपि कुर्युः। तर्हि तदेव सक्रियता आवश्यकी इति वयं पुनः पुनः स्मारयामः। कमपि बलेन न कुर्मः, किमपि प्रेरयामः। अस्तु। सर्वेषां क्षमता समाना न भवेत्, किन्तु वयं सर्वेभ्यः अवसरं दद्मः। सर्वैः अत्र सहभागः स्वीकरणीयः। हा, वर्गे व्याकरणस्य यथावश्यकं स्पष्टीकरणं भवेत्, किन्तु दीर्घं व्याख्यानं कदापि न भवेत्। यतः एतस्य वर्गस्य उद्देशः अस्ति वर्गार्थीनां ज्ञानस्य आधारेण सम्भाषणस्य अभ्यासः, न तु पाठनं व्याख्यानं नास्ति अत्र। किञ्चित् 30 सेकेण्ड्स् मध्ये वयं व्याकरण अंशान् वक्तुं शक्ष्यामः चेत् वदामः। बहु दीर्घव्याख्यानम् अत्र मास्तु, पाठनं न आवश्यकम्, अत्र सम्भाषणस्य अभ्यासः आवश्यकः अस्ति। अस्तु। हा, तर्हि एतावत्पर्यन्तं स्पष्टं वा? तर्हि किं करणीयं? प्रथमदिनद्वये किं कुर्मः? यथा मया उदाहरणे उक्तम्, एकं विषयं स्वीकृत्य ते निमिषद्वयं वदेयुः।
ये विषयाः सुलभाः विषयाः, यस्य विषये वयम् अस्माकं चिन्तनम् एव नावश्यकं, तादृशपदानि एव दातव्यानि। यथा अत्र उदाहरणानि सन्ति, भवन्तः लिखन्तु। एतत् एतां सञ्चिकाम् अहं गणे अपि स्थापयामि। एतानि पदानि लिखन्तु। अन्य एतादृशानि पदानि सन्ति चेत् तानि अपि भवन्तः दातुं शक्ष्यन्ति। तत्र गणे वर्गे वयं एतानि पदानि वदामः। एतेषु एकः यः भाषणं करोति तस्य कृते पदं दद्यात्। भाषणकारः स्वयं चयनं न कुर्यात्। किमर्थम् एतद् कृतं? सः पूर्वसिद्धतां कृत्वा न आगच्छति इति, तावदेव। अस्तु। एतत् दिनद्वयं कुर्मः वयं। सर्वेषां कृते अवसरं दद्मः। 18-19 मार्च् दिनद्वयं वयम् एतदेव कुर्मः। एकस्य कृते एकम् अवसरं दद्मः। तत् चक्रं समाप्तं चेत् पुनः एकवारम् अवसरं दद्मः। एवं दिनद्वयम् एतदेव कुर्मः वयं, प्रथमदिनद्वयं। तृतीयदिनं किं कुर्मः? अनन्तकथारचना। एतद् यथा सर्वे जानन्ति इति मन्ये, नो चेत् अत्र पश्यन्तु। एकं वाक्यम् उच्यते, अन्यः तस्य वाक्यस्य सम्बन्धितम् अग्रिमं वाक्यं वदेत्। कथा समीचीना भवेत् इति चिन्ता मास्तु, यतः अत्र सम्भाषणं मुख्यमस्ति, न तु कथा। एतद् सामूहिकचर्चारूपेण भवति। एकैकं वाक्यं वदति, किन्तु अत्रापि समयस्य निर्बन्धः अस्ति एव। 7-8 निमेषाः भवेत् अत्र। किमर्थं निमिषद्वयमेव स्थापयामः चेत् बहु लघु भवति। अत्र सामूहिकचर्चा रूपेण अस्ति खलु, सर्वैः एकैकं वाक्यम् उच्यते अत्र। एकैकं वाक्यं वदेत्, तदा सर्वैः तत्र जातानां दोषाणां लेखनं करणीयं सर्वैः। एवं चक्ररूपेण सर्वेषां कृते अवसरः दातव्यः। एका कथा सर्वैः रचिता 7-8 निमेषेषु, तर्हि तस्य दोषाणां चर्चां कुर्मः। अनन्तरं पुनः एषः चक्रः अग्रे भवति। वर्गस्य आरम्भे एव यथा अनन्तकथारचना भवति, अनन्तकथारचना नाम किम् इति वयं पूर्वमेव वदामः। सर्वे न जानीयुः। अस्तु, तत्र तादृशमेव असत्यकथनम्। एकम् असत्यवाक्यम् उच्यते, अन्यद् असत्यकथनं। वाक्ययोः सम्बन्धः अत्र नास्ति, अत्र अस्ति। इत्युक्ते उदाहरणार्थम् अत्र अनन्तकथारचनामध्ये एकः युवकः अस्ति, सः वनं गच्छति, वने एकं व्याघ्रं पश्यति। एवं कथा कुत्र कुत्रचित् गच्छति, किन्तु सम्बन्धः अस्ति वाक्ययोः, अत्र नास्ति। इत्युक्ते पश्यन्तु, मम गृहे व्याघ्रः अस्ति, अहं सूर्यलोकं गतवान् इति एवमेवं किमपि भवतु, अत्र वाक्ययोः सम्बन्धः नास्ति। तथापि अत्रापि वयम् एवमेव दोषान् लिखामः। 7-8 निमेषाः भवतु, सामूहिकचर्चारूपेण भवति, एकैकस्य कृते एकैकः अवसरः। किन्तु तत् क्रमेण भवेत् इति अपि नास्ति, किन्तु सर्वैः तत्र सहभागः स्वीकरणीयः। अनन्तरं सर्वैः दोषाः लेखनीयाः। अनन्तरं 7-8 निमेषाणाम् अनन्तरं वयं तस्य चर्चां कुर्मः। एतत् तृतीयदिने अनन्तकथारचना, सत्यवाक्यकथनं। चतुर्थे दिने दीर्घवाक्यरचना। एतदपि वयं सम्भाषणशिबिरे कृतवन्तः खलु। एतत् सामूहिकं भवितुमर्हति, व्यक्तिगतमपि भवति। एकस्मिन् एव वाक्ये सर्वाः विभक्तयः योजनीयाः यावत् शक्यते। प्रथमं क्रियापदं वक्तव्यम्, अनन्तरम् एकैकं पदं योजयित्वा तस्य वाक्यस्य विस्तरणं भवेत्। वाक्यं यावत् दीर्घं भवितुं शक्यते तावत् दीर्घं वयं कुर्मः।
यथा ददाति, बालकः ददाति, बालकः पुस्तकं ददाति, बालकः पुस्तकं हस्तेन ददाति, बालकः पुस्तकं शालायां ददाति इत्यादि इत्यादि योजयित्वा यावत् दीर्घं शक्यते तावत् कुर्मः। सर्वं योजयामः तत्र, न केवलं विभक्ति, तत्र विशेषणानि अपि योजयितुं शक्यते। एतत् सर्वं कुर्मः। एतस्य कृते अपि समयनिर्बन्धः भवेत्, 7-8 निमेषाः वा प्रायशः अत्र तस्य ततोपि अधिकं न गच्छति एव। तर्हि अत्र समयस्य तावत् निर्बन्धस्य आवश्यकता न दृश्यते। यावत् दीर्घं शक्यते तावत् दीर्घं कुर्मः। अनन्तरं तत्रापि सर्वैः लेखनीयम्। एकैक दोषाणां लेखनं, दोषाणां चर्चा इति सर्वत्र अनिवार्यमेव। तद्विना एषः वर्गः एव नास्ति। तर्हि एतद्वयं वारं वारं स्मारयामः। अनन्तरं दिनचर्याः वा विशेषदिनस्य वृत्तकथनम्। अद्य वा ह्यः वा कस्मिंश्चित् विशेषदिने आदिनं मया किं कृतम् इति ते वदेयुः निमिषद्वये। यत्रापि वैयक्तिकमेव भवति, अत्र सामूहिकं न भवति। तर्हि एतत् चतुर्थे दिने एतत् कुर्मः, दीर्घवाक्यरचना तथा दिनचर्याः कथनं। पञ्चमे दिने सामूहिकी चर्चा भवेत्। तत्र वर्गस्य नियमः यथा पूर्वम् अनुसरणीयः एव। तत्र एते विषयाः चर्चायाः विषयाः भवितुमर्हन्ति। संस्कृतप्रचारः कथं करणीयम् एतस्य विषये, प्रदूषणनिवारणं चर्चा, सामूहिकी चर्चा अस्ति। संस्कृतस्य आवश्यकता, दूरवाण्याः सदुपयोगः कथं करणीयः, अन्यविषयाः अपि भवितुमर्हन्ति। किन्तु यस्य अधिकवाक्यानि सुलभतया आगच्छन्ति तादृशाः एव भवेयुः। सर्वे एकैकं वाक्यं वदेयुः। श्रोतारः दोषाणां लेखनं यथा पूर्वम् अस्ति तथा एव समयनिर्बन्धनमपि अत्र आवश्यकमस्ति। सुलभविषयाः भवेत् यत्र बहूनि वाक्यानि आगच्छन्ति। एतत् पञ्चमे दिने। इतोपि एकः उपक्रमः नाम तत्र एव भाषाक्रीडा, शब्दवाचनम्। अत्र एव वयं नोदनं कुर्मः। शब्दवाचनं नाम किम् इति अत्र स्पष्टतया आगच्छति। भवन्तः पठन्तु। अनन्तरम् आलयान्तान् शब्दान् वदतु इति। यथा देवालय, कार्यालय, विद्यालय, न्यायालय, आलय इति आगच्छति खलु, तादृशं। न्यायालयः अस्तु। वयं पूर्वमेव लिखित्वा आगच्छामः चेत् तदपि स्पष्टं भवति। गतिसादृशान् इकारान्त स्त्रीलिङ्गपदान् वदन्तु। मतिः, कृतिः, धृतिः। एवं भवन्तः किञ्चित् भिन्नमपि कर्तुं शक्ष्यन्ति। धावनं, लेखनं, क्रीडनं, पठनम् इति अस्ति तादृशं। भोजनं, क्षालनम् इत्यादि इत्यादि। मान्, धीमान्, श्रीमान्, कृतिमान्। एवम् अत्र पश्यन्तु, शब्दवाचनम् इति अस्ति। शब्दसङ्ग्रहः सम्यक् भवति अत्र। तर्हि एतादृशं वयं दत्वा वयं शब्दानाम् अभ्यासं कारयामः। षष्ठे दिने सप्तककारान् उपयुज्य प्रश्नकरणम्। वर्गार्थीषु एकः वदेत् अहं शिक्षकः, सर्वे तम् उद्दिश्य प्रश्नं कुर्युः। एतदपि वयं सम्भाषणशिबिरे सामान्यतः कारयामः। अहं शिक्षकः इति सः एकैकस्य प्रश्नस्य अनन्तरम् उत्तरं दद्यात्। एवम् एकस्य अनन्तरम् अपरस्य कृते अवसरः दातव्यः। तत्रापि सर्वैः दोषलेखनं तु करणीयं। समयनिर्बन्धः अपि भवेत्, तस्य परिशीलनं, निवारणम् इत्यादि सर्वं भवति एव। तदेव एकम् उदाहरणम् अत्र दत्तमस्ति। भवान् किं चालयति, कार्यं किमर्थम् एतद् कुर्मः। इतोपि एकः षष्ठे दिने भाषाक्रीडा नाम आवश्यकः इति अत्र अस्ति। आसन्दः आवश्यकः, लेखनी आवश्यकी, पुस्तकम् आवश्यकम्। एतादृशं वयम् अभ्यासं कारयामः। भवन्तः किञ्चित्
पठन्तु एतत् लिङ्गभेदज्ञानं सम्यक् भवति। सप्तमे दिने संवादः भवेत्। लोकयानस्थानके वा गृहिण्योः संवादः, कार्यालये, शालायां, मन्दिरे इत्यादि 5 निमेषाणां भवतु, द्वयोः भवतु। अनन्तरं यथा पूर्वं परिशीलनमपि, बन्धुवर्णनं, बन्धुकार्यविवरणम् इति एतदपि अत्र अस्ति। माता पिता एतेषां कृते, मम पिता कृषकः अस्ति, सः प्रतिदिनं क्षेत्रे कार्यम्, एवं तस्यापि विषये तस्यापि विषये ते वदेयुः, ते वर्णनं कुर्युः। बन्धुकार्यविवरणं, सः वैद्यः अस्ति चेत् वा किं किं करोति, अस्मिन् समये अमुकः मम बन्धुः अमुक क्षेत्रे अमुकं कार्यं करोति इति, मम माता अस्मिन् समये पाकशालायां पाकं करोति। भवन्तः उदाहरणं द्वयं त्रयं वदन्ति, ते सर्वे वदन्ति। अस्तु, अष्टमे दिने चर्चा पर अपरः, एतदपि जनद्वयस्य भवेत्, सामूहिकमपि भवितुमर्हति, तत्र जनद्वयस्यापि शक्यते। एकः परस्य विषये एकः वदेत्, अपरः इत्युक्ते उदाहरणं पश्यामः, जनसंख्या देशस्य दौर्बल्यं वा शक्तिः वा, महिला वृत्तिं करोतु, वृत्तिं करोति, तेन लाभः वा हानिः वा, करणीयं वा न करणीयं वा, तदपि शक्यते। एतादृशम् अन्तर्जालः लाभः वा हानिः वा, तेन सद्यक्शिक्षणम्, एवम् अन्य चलदूरवाणी लाभः हानिः इति। अनन्तरं तन्त्री वार्ता कारणविवरणम् इति अस्ति एका क्रीडा। नाम तन्त्रीवार्ता नाम टेलिग्राम् इति वदामः खलु, तत् टेलिग्राम् यथा भवन्तः जानन्ति बहु लघु एव भवति, तत्र त्वरया प्रस्थीयताम्, इत्युक्ते किमपि एमर्जेन्सी अस्ति वा अपघातः जातः स्यात्, तदर्थम् आगन्तुं सूचयति, अभिनन्दनानि, किमपि कार्यं साधितम् अस्ति तदर्थम् अभिनन्दनं वदति। एवं किमर्थम् एतादृशं प्रेषितम् इति कल्पनां कृत्वा वयं वदामः। अनन्तरं चित्रवर्णं, चित्र दृष्ट्वा प्रश्नाः, एतद् वयं जानीमः खलु। अत्र चित्राणि न स्थापितानि, इदानीं भवन्तः गूगल् मध्ये दृष्ट्वा उपयोगं कुर्वन्तु, नो चेत् अहमपि अत्र चित्राणि स्थापयामि। एवमेव यदि अहम् अन्तिमदिने यदि अहं मुख्यमन्त्री भविष्यामि, किं किं करोमि, एवं तादृशम्। अस्तु, अत्र प्रश्नाः सन्ति वा? एतदहं लिङ्क् ददामि, एतस्य लिङ्क् गणे स्थापयामि, भवन्तः सर्वे द्रष्टुं शक्नुवन्ति। प्रश्नाः सन्ति वा? किमपि प्रष्टव्यं वा? यत्किमपि प्रष्टव्यमस्ति पृच्छन्तु कृपया। एषा रूपरेखा अस्ति, प्रतिदिनं किं स्वीकरणीयम्, एतद् ईमेल् द्वारा प्राप्यते वा गणे केनापि प्रेषितं, माध्यमेन प्रेषितं वा? उत्तमं, तर्हि चिन्ता नास्ति, उत्तमं। वर्गशिक्षकाः इति अस्ति, तत्र प्रेषितमस्ति, पश्यतु, गणे प्रेषितमस्ति। भवन्तं गणे न योजितं चेत् अभिजित् योजयति। अस्मि गणे, अस्मि गणे अस्मि। अस्तु, अस्माभिः यत्र एषः क्रमः अस्ति यत्र तत् पालनीयं। किमर्थं वदामि, यथा अमुक शिक्षकस्य कृते अमुक एव छात्राः इति निर्बन्धः नास्ति खलु।
तेन वयम् अन्यत् किमपि पाठयामः चेत् नो चेत् एतेन क्रमेण न पाठयामः चेत् तेषां कृते समस्या भवति। तर्हि यत्र यः क्रमः दत्तः अस्ति तादृशमेव वयं तत्र वर्गं चालयामः। तथैव स्तरानुगुणम् एषः अस्ति स्तरवर्धनार्थं स्तरानुगुणमपि एषः क्रमः वर्तते। प्रतिदिनस्य स्तरः इति चिन्तयामः चेत् प्रतिदिनं स्तरवर्धनमपि भवति न? सत्यं सत्यं। अन्यत् किमपि प्रष्टव्यं वा?